ॐ श्रीजालपादेव्यै नमः। द्वादशोऽध्यायः। ध्यानम्। ॐ विद्युद्नाम समः प्रमं मृगपतिस्कन्धस्थितं वेषणं कन्याभिकरबालखेटविलसत् दस्ताभिरासेवितम् हस्तश्चक्रगदाशिखेटविशिखांश्च चापं गुणं तर्जनीं बिभ्राणामनलात्मिकं सजिधरं दुर्गां त्रिनेत्रं भजे। ॐ देव्युवाच एभिस्तवश्च मानित्यं तुष्यते असमायित तस्याहं सकलं वादं नाशयिष्याम्य संशयम्। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद् वदं शुम्भनिशुम्भयो। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतस श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापद भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम्। शत्रुतो न भयं तस्य दस्युतो वा न राजत न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितै श्रोतव्यं च सदा भक्त्या परं स्वस्थजनं वितत्। उपसर्गान् शेषां तु महामारिसमुद्भवान् तथा त्रिवेदमुत्पातं महात्म्यं समयन्मम। यत्रैतत् पठ्यते सम्यग् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। बलिप्रदाने पूजाय मग्निकार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्य श्राव्यमेव च। जानता जानता वापि बलिपूजां तदा कृतं प्रतिचिष्याम्यहं प्रेत्य वह्निहोमं तदा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिके तस्य ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितो सर्वबाधाभिनिर्मुक्तो धनधान्यसुतान्वितो मनुष्यो मत्प्रसादेन भविष्यति न संशय। श्रुत्वा ममैतन्माहात्म्यं तदा चोत्पतय शुभा पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। ह्रीपव संशयं यान्ति कल्याणं च प्रपद्यते नन्दते च कुलं पुंसं महात्म्यं मम श्रेणुताम्। शान्तिकर्मणि सर्वत्र तदा दुःस्वप्नदर्शने ग्रहपीडासु च ग्रासु महात्म्यं शृणुयान्मम। उपसर्गसमं यन्ति ग्रहपीडाश्च दारुणा दुःस्वप्नं च निवेदितं सुस्वप्नमुपजायते। बालग्रहाविभूतानां बालानां शान्तिकारकं सङ्गातवेदे च निर्णं मैत्रेयकरणमुत्तमम्। दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्ष्यो भूतपिशाचानां पठनादेव नाशनम्। सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैतगन्धदीपैस्तदुत्तमैः विप्राणां भोजनैर्होमैः प्रक्षणीयैरर्निजम् अन्नैः च विविधैर्भोगैः प्रदानैर्वत्सरेणया। प्रीतिर्मे क्रियते सास्मिन् सक्रेषु चरिते श्रुते श्रुतं हरति पापानि तदारोग्यं प्रयच्छति। रक्ष्यं करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिवारणम्। तस्मिन् श्रुते वैरीकृतं भयं पुंसां न जायते युष्माभिः तुतयो याच ब्रह्मर्षिभिः कृता। ब्रह्मणा च कृता तातु प्रयच्छन्ति शुभां मतिम्
अरण्ये प्रान्तरे वापि दावाग्ने परिवारित दस्युभिर्वावृतः शुण्डे गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञक्रुद्धेन च ज्ञप्तो वध्यो बन्धगतोऽपि वा आगोणितो वा तेन स्थितपोते महानवे पतस्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन्मवैतचरितं नरो मुच्येत सङ्कटात् मम प्रभावसिंहाद्यादस्यवो वैरिण तदा दुराद्देव पलायन्ते मरतश्चरितं मम। ऋषिरुवाच इत्युक्ता सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानं तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारन्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारय दैत्याश्च देवनीयते शुम्भदेव रिपौ युधे जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीरे शेषापातलमाययो एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपा जगतः परिपालनम् त्वयैतन्मुह्यते विष्णुं सैव विष्णुं प्रसूयते सा याचिता च विज्ञानं तुष्टहृदिं प्रयोजते व्याप्तुं तयेतसः कौलं ब्रह्माण्डं मनुजेश्वर महाकाले महामारी स्वरूपया शैव काले महामारी शैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानं शैव काले सनातनी भवकालीनं शैव लक्ष्मीर्वृद्धिप्रदा गृहे शैव्याभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धा दिवे तदा ददाते वित्तं पुत्रं च मतिं धर्मे गतिं शुभाम्। ओम मार्कंडेय पुराणे सावणिके मन्वन्तरे देवी महात्म्ये फलस्तुतिर्नाम 12।